अस्मद्गुरुभ्यो अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। श्रीमद्वेदान्तदेशिकः श्रीमद्गीताभाष्यतात्पर्यचन्द्रिकायां द्वितीयोऽध्यायः। तत्र द्वादशः श्लोकः नत्वेवाहम् इत्यादि। तत्र भाष्यस्य अनुवर्तनम् एवं भगवतः सर्वेश्वरादिति। तात्पर्यचन्द्रिकायां कुत्र अस्ति? अपि तु भविष्याम एव यथाहं सर्वेश्वरः परमात्मा नित्य इति नात्र संशयः। तथैव भवन्तः क्षेत्रज्ञाः आत्मानोऽपि नित्या एव इति मन्तव्याः इति भाष्यं। तत्र तात्पर्यचन्द्रिका अप्रस्तुतस्वनिर्देशस्य दृष्टान्तार्थतां तत्र अहमिति निर्देशाभिप्रेत सर्वेश्वरत्व सर्वात्मत्वाभ्यां नित्यत्वोपपत्तिं दार्ष्टान्तिके च नित्यत्वसंभावनाञ्च आह। दृष्टान्तः स्वामेव दृष्टान्तरूपेण स्वीकृत्य दार्ष्टान्तिकः जीवात्मा। यथा अहं परमात्मा नित्यः तथा त्वमपि जीवः नित्यः इति। तत्र जीवः दार्ष्टान्तिकस्थानं, स्वयं तु यद् दृष्टान्तस्थानं। स्वां दृष्टान्ते निर्दिष्टं वदति अहं सर्वेश्वरः अहं परमात्मा इति विशेषणद्वयं वदति। यदि स्वस्मिन् नित्यत्वं वर्तते, कारणं किम्? अहं सर्वात्मा अहं सर्वेश्वरः। अतः सर्वेश्वरत्वात् सर्वात्मत्वात् यथा मयि नित्यत्वं तथा भवन्तः अपि क्षेत्रज्ञाः आत्मानः नित्याः दार्ष्टान्तिके नित्यत्वसंभावनाम् आह। नित्यत्वम् इत्याकारकं सम्भवति इति उपपादयति। स्वस्मिन् ईश्वरत्वस्य सर्वान्तर्यामित्वस्य सत्त्वात् स्वस्मिन् नित्यत्वं, स्वयमपि आत्मा एव। अहम् आत्मा सर्वेश्वरत्वात् परमात्मत्वात् नित्यः, अतः भवन्तोऽपि आत्मानः। आत्मत्वं वर्तते भवत्सोऽपि। आप्लव्याप्तौ व्याप्यवर्तित्वम्, अतः भवन्तोऽपि नित्याः आत्मत्वान् नित्याः। नाम भवत्सु नित्यत्वसंभावनां वक्ति। नित्यत्वं भवत्स्वपि सम्भवति। मयि यथा नित्यत्वं वर्तते तथा न स्यात्। यतोहि मयि नित्यत्वेन सह सर्वेश्वरत्वं परमात्मत्वं वर्तते। अतः मयि विद्यमाननित्यत्वं सर्वात्मत्व सर्वेश्वरत्व उपपत्तिना साधितम्। अतः मयि विद्यमाननित्यत्वं भवत्सु विद्यमाननित्यत्वापेक्षया भिन्नम्। सर्वेश्वरनिष्ठ परमात्मा सर्वेश्वरत्व सर्वात्मत्वादि आधारेण मयि नित्यत्वं समायाति। परन्तु अहमात्मा भवन्तोऽपि आत्मानः, अतः भवत्सु नित्यत्वम् इत्याकारकं सम्भवति इति दार्ष्टान्तिके जीवे यथा स्वस्य नित्यत्वं तथा नित्यत्वम् इत्येवं रूपेण उपपादयति। यथा इत्यादिना यद् नित्यत्वसंभावनाञ्च आह। यथा अहं सर्वेश्वरः कालत्रयवर्तिनः सर्वस्यापि अधिपतिः। सर्वस्य अधिपतिः चेत् सर्वम् इत्यनेन कालत्रयवर्ति सर्वं सर्वस्य अधिपतिः अहं भवेन् चेत् सर्वे यदा भवन्ति तदा मयापि वर्तितव्यं।
नाम भूतेपि मया वर्तितव्यं भविष्यति अपि वर्तितव्यम् इदानीमपि भवेयमेवाहम् अतः अहं नित्यः यद् कथं यद् सर्वस्य अधिपतिः कथं न कालत्रयवर्ती कथं च सर्वेषां नियन्ता केनचित् कदाचित् निरुध्येत यद् कदाचित् विद्यमानः यद् कस्यापि सर्वस्यापि ईश्वरः भवितुं नार्हति अहं कदाचित् आगच्छामि अहं सर्वेषामपि नियन्ता इति वक्तुं न शक्यते मया तत्र भाव्यं स्वयं भवामि वा अन्यद्वारा भवामि वा परन्तु मया भाव्यं केचन CCTV द्वारा भविष्यन्ति केचन स्वस्व अधिकारिद्वारा तत्र भविष्यन्ति अतः कार्यं तत्र भवति एवं परमपुरुषः सर्वत्रापि भवेत् तदानीमेव सः सर्वेश्वरः ब्रह्मा इंद्र वरुणादि देवतादिद्वारा तत्र भवति न केवलं तावदेव स्वयमपि अन्तर्यामी रूपेण भवति अतः सामान्यरूपेण अधिकारिद्वारा वृत्तित्वं अन्यद्वारा वृत्तित्वं सर्वेषां सम्भवति परमात्मा अन्यद्वारापि तत्र विद्यमानः सन् स्वयं तैः सह तत्र भवति इति तदीयसर्वेश्वरत्वे तदीयव्याप्तौ विशेषः इत्याकारकः वर्तते एव अतः तत्तादृशं तत्र दर्शयति यत्र कालत्रयवर्तिनः सर्वस्य अधिपतिः कथं न कालत्रयवर्ती कथं च सर्वेषां नित्या नियन्ता केनचित् कदाचित् निरुध्येत अतः सर्वस्यापि नियन्ता यद् सर्वकालेष्वपि भवेदेव अतः तदीयं नित्यत्वं सर्वेश्वरद्वारा उपपन्नं भवति स्यादितं भवति परमात्मा परः आत्मा कथं चेत् देशकाल अनवच्छिन्नव्याप्तिः अतः परमात्मा येषोऽपि आत्मा सोऽपि आत्मा जीवापेक्षया सः परः कथम् इति चेत् एषः कालत्रयवर्तिनि आत्मरूपेण भवितुं नार्हति जीवः परमात्मा तु कालत्रयवर्तिष्वपि आत्मत्वेन रूपेण भवति एवञ्च देशेनापि तदीयव्याप्तिः सावधिका न भवति निरवधिका भवति अतः देशकाल अनवच्छिन्ना व्याप्तिः अस्य तु एतस्मिन् देशे एतत् काले व्याप्तिः यावत्पर्यन्तम् एतत् शरीरं भवति तावत्पर्यन्तम् अयं जीवात्मा स्वकीयधर्मभूतज्ञानद्वारा सम्पूर्णे देहे व्याप्य भवति इतः बहिः तदीया व्याप्तिः न भवति एवञ्च यदा एवं रूपेण समुत्पन्नः तदानीमेव एतत् काले एव तदीया व्याप्तिः सम्भवति अग्रिमजन्मनि एतस्य व्याप्तिः एतत् शरीरे न भवति अतः कालावच्छिन्नत्वेन देशावच्छिन्नत्वेन व्याप्तिः जीवात्मनां परमात्मनः तु देशकाल अनवच्छिन्नत्वेन रूपेण व्याप्तिः अतः देशकाल अनवच्छिन्नत्वेन भवितव्यं चेत् सः नित्यः एव भवेत् पूर्वकालेपि विद्यमाने पदार्थे व्याप्य वर्तते भविष्यति अपि वर्तते कारणेपि व्याप्य भवति कार्येपि व्याप्य भवति कार्यकालः आनन्तरिकः कारणकालः पूर्वः अतः पूर्वेपि भवति इदानीमपि भवति इति चेत् तस्यैव परमात्मत्वं सिद्ध्यति यः नित्यः अतः तत्तादृशं नित्यत्वम् अस्य परमात्मनः सर्वेश्वरस्य परमात्मत्वेन एतस्य कृते साधितं भवति अतः परमात्मत्वेन उपपद्यते अस्य नित्यत्वं कस्य परमात्मनः परं ब्रह्मणः इत्यर्थः अतः तद्दर्शयति देशकालरूप स्वरूप अनवच्छिन्नव्याप्तिः देशेन अनवच्छिन्नत्वं कालेन अनवच्छिन्नत्वं स्वरूपेणापि अनवच्छिन्नत्वं नाम प्रत्येकस्मिन्नपि वस्तुनि पूर्णरूपेण व्याप्य भवति कारणावस्थायामपि व्याप्य भवति कार्यावस्थायामपि व्याप्य भवति नाम मृत्तिकायामपि व्याप्य भवति घटेपि व्याप्य भवति तन्तावपि व्याप्य भवति पटेपि व्याप्य भवति अतः तदीयं स्वरूपेणापि अनवच्छिन्नव्याप्तिः
परमात्मपदनिरुक्ति अत्यनैव परमात्मपदस्य अतः परम आत्मा सः श्रेष्ठः आत्मा परः आत्मा कुतः इति चेत् देशकालस्वरूप अनवच्छिन्नत्वेन रूपेण एषः व्याप्य भवति अतः अयं परः आत्मा स तु जीवः अपरः आत्मा इत्यर्थः इति तथा च व्याप्तत्वात् व्याप्यैः यस्य न नाशः व्याप्यः अयम् अतः व्याप्यैः यस्य नाशः न भवति यः व्याप्य भवति तस्य नाशः व्याप्येन न भवितुमर्हति नाम कार्येण नाशः कारणस्य न भवितुमर्हति कारणस्य नाशः कारणविघातेनैव भवितुमर्हति तस्य च विघातो नास्ति अतः परमपुरुषः नित्यो भवति इत्यभिप्रायः इति सर्वात्मत्वेन सर्वकालवर्तित्वं च सिद्धं सर्वात्मायम् अतः सर्वेष्वपि कालेषु एषः भवेदेव ननु यः प्रत्यक्षयोग्ये जीवातिरिक्ते जीवेपि संशयते सः कथं ततो व्यतिरिक्ते अत्यन्त अगोचरे परमात्मनि निस्संशयः स्यात् उच्यते न ह्यसावर्जुनः पुरुषं शाश्वतं ननु इति एकः आक्षेपः देहातिरिक्ते जीवेपि संशयते सः आत्मा परमात्मा जीवेपि व्याप्य भवति उत न इत्यत्र संशयो भवति अस्ति इति कथं वयं दर्शयितुं शक्नुमः एवञ्च अत्रापि पुस्तके अथवा घटे अन्तर्यामिरूपेण सः वर्तते इति कथं वयम् अवगन्तुं शक्नुमः संशयः एव खलु अस्मत्कृते भवन्तः वदन्ति इति विचारः अन्यः परन्तु संशयस्तु भवत्येव एतादृशे संशयविशिष्टे एतस्मिन् प्रत्यक्ष अयोग्ये जीवेपि संशयते कथं ततोप्यतिरिक्ते अत्यन्त अगोचरे परमात्मनि निस्संशयः स्यात् पश्यतु एषः जीवः एतस्मिन् वर्तते इत्यत्रैव अस्मत्कृते संशयः प्रत्येकस्मिन्नपि वस्तुनि तर्हि प्रत्येकस्मिन्नपि वस्तुनि परमात्मा वर्तते इति कथम् अस्मत्कृते संशयो न स्यात् एतत् शरीरे जीवोऽस्ति इत्येतस्मिन् विषये एव वयं झटिति अवगन्तुं न शक्नुमः तत्र संशयः भवत्येव प्रत्यक्षेणैव वर्तते प्रत्यक्षेणैव वयम् अनुभवामः तथापि अत्रैव अस्मत्कृते संशयो वर्तते किं जीवः एव अस्ति किं प्राणः न स्यात् वा प्राणमेव वयं जीवमिति किमर्थं न वदामः अतः कदाचित् बुद्धिरेव स्यात् इत्यादिरूपेण भिन्नभिन्नरीत्या वयं संशयं प्राप्नुमः अत्रैव संशयो अस्ति चेत् परमात्मा सर्वत्र व्याप्य वर्तते जीवात्मनि अपि व्याप्य वर्तते इत्येवं रूपेण वयं कथम् अवगन्तुं शक्नुमः तत्रापि तु संशयो भवत्येव खलु परमात्मनि तु निस्संशयः कथं स्यात् इति चेत् उच्यते न हि असौ अर्जुनः पुरुषं शाश्वतं दिव्यं पश्यन्तु अर्जुनस्य कृते स्वयं व्याप्य भिन्नरूपेण परमात्मापेक्षया अस्मि एतत् शरीरात् अहम् अतिरिक्तः इत्येवं रूपेण ज्ञातुं न शक्नोति अयमर्जुनः परमात्मविषये कथं तस्य कृते संशयः न स्यात् सत्यं यतोहि सः अहं विजयं प्राप्नोमि चेदपि मदीयाः जनाः न भवन्ति मदीयाः बान्धवाः न भवन्ति चेत् अहं राज्यसुखमपि अनुभोक्तुं न शक्नोमि तद्दुःखे एव भवामि एवञ्च कोऽर्थः केवलं शरीरसम्बन्धमेव उपलक्ष्य सः चिन्तयन् वर्तते आत्मसम्बन्धः तेन न चिन्तितः अपि अतः एतत् शरीरापेक्षया जीव इति कश्चित् वर्तते इत्येतस्मिन् विषये एव तस्य अर्जुनस्य कृते संशयो वर्तते अत एव बन्धुस्नेहेन सह पूर्णरूपेण व्यग्रः अभवत् एवञ्चेत् एतेषां सर्वेषामपेक्षया जीवानामपेक्षयापि एकः परमात्मा वर्तते यो हि परमात्मा जीवात्मनामपि सर्वेषाम् अन्तर्यामी
इति कथमवगन्तुं शक्नोति? तद्विषये तस्य कृते संशयो न स्याद् वा? परमात्मतत्त्वविषये तस्य तु संशयो निर्गतः एव न भवति खलु। एवञ्च एषः आत्मज्ञानी कथं स्यात् इत्येवं रूपेण संशये सति उच्यते। असौ अर्जुनः पुरुषं शाश्वतं दिव्यम् इत्यादेः स्वयं वक्ता। नारद असित देवल व्यासादि परमऋषि शतवचन विदित परब्रह्मभूत परमपुरुष स्वभावः प्रत्यक्षीकृत पुरंदर लोक सकल अस्त्रमंत्र तपः प्रभावादिः निरतिशय गुरुदेवता भक्तिः अस्खलित वर्णाश्रमाचारः धर्मलोप भयविह्वलः शोकातिरिक्तमात्मानं देहातिरिक्तमात्मानं ईश्वरञ्च आत्यन्ताय नास्ति इति भ्राम्यति न हि भ्राम्यति ततर्वया। असौ अर्जुनः पुरुषं शाश्वतं दिव्यम् इत्येवं रूपेण तस्य वक्तायं तमहं प्रपद्ये इति वक्ति। पुरुषं शाश्वतरूपेण विद्यमानं नित्यरूपेण विद्यमानं परमपुरुषम् अहं नौमि प्रणमामि शरणागतो भवामि तस्य शरणं गच्छामि इत्येवं रूपेण उपवादि तस्य वक्ताय। अयम् अर्जुनः सामान्यः नास्ति, अनेकमन्त्राणां साक्षात्कर्ता। एतत् साधनार्थं प्राप्त्यर्थं साधनादिकम् अनुष्ठितवान्। कायक्लेशरूपं तपः तेन अनुष्ठितं। किं देहातिरिक्तम् आत्मानं नावगच्छति तर्हि एतादृशं सर्वं भवितुमर्हति? बहूनां महतां परमऋषीणाम् अनुग्रहे आगतः। कीदृशानां वदति पश्यतु। नारद असित देवल व्यास इत्यादिभिः प्रणीत परमऋषि प्रणीत वचनानाम् अनुसन्धाता वचन विदित परमपुरुष परमपुरुष परब्रह्मभूत परमपुरुष स्वभावः परमपुरुष स्वभावः विदितः तत्रन्वयः विदितः परमपुरुष स्वभावः कथं विदितः? एतेषां वचनात् विदितः नाम एतेषां सच्छास्त्राणाम् अध्ययनकर्तायम् अध्येतायम् प्रत्यक्षीकृत पुरंदरलोक सकल अष्टमंत्र प्रभावादि। पुरंदरलोके देवलोके विद्यमानानां सकलानामपि अस्त्राणां तन्मन्त्राणाञ्च प्रभावादिकं निखिलमपि तेन अनेन अर्जुनेन साक्षात्कृतः प्रत्यक्षीकृतः। तत्सर्वं सामान्येन भवितुं नार्हति। तपः इत्यादि बलं एतस्मिन् भवति चेदेव तद्भवितुमर्हति। एतस्य गुरुदेव भक्तिः अपि निरतिशया। तत्सर्वं वयं महाभारते बहुत्र आलोकनेन अवगन्तुमपि शक्नुमः। एषः आचारविचारादिनिष्ठः आश्रमधर्म अनुपालकः स्वस्य वर्णधर्म अनुपालकः। एतादृश वर्णाश्रमधर्मादि आचार अनुष्ठानादिकं नाम वर्णाश्रमधर्म अनुगुण आचार अनुष्ठानादिकं यदि नास्ति तर्हि एषः स्वकीय तपः प्रभावादिना बहूनाम् अस्त्रमन्त्र तन्त्रादीनां साक्षात्कारं प्राप्तुमेव न शक्नोति। मूलं तु तदेव खलु आचार अनुष्ठानादिकं तदपि आसीत्। यत्र क्वापि स्वकीय आश्रमधर्मो वा वर्णधर्मो वा लुप्तो भवति चेत्
तेन भीतः भूत्वा विह्वलो भवति अयं धर्मलोपभयविह्वलः अयो असौ अर्जुनः यत् किमेषः देहातिरिक्तः यत् आत्मानम् ईश्वरञ्च आत्यन्ताय नास्ति इति भ्राम्यति न ह्यसौ भ्राम्यति आत्यन्तम् आत्यन्तलोकः इति चेत् आत्यन्तिकलोकः मोक्षलोकः मोक्षलोकाय जीवस्वरूप अधिगमनं परमात्मस्वरूपस्य साक्षात्कारः एतदुभयमेव एतद्द्वारा एव अस्मत्कृते मोक्षो भवति इत्येतस्मिन् विषये तस्य कृते किं भ्रमो भवति सर्वथा नाम देहातिरिक्तम् आत्मानमपि जानाति आत्मातिरिक्तं परमात्मानमपि एषः जानात्येव किमर्थं शोचति तदानीं क्या किमर्थं शोचति तदानीं अतएव वदन्ति शोकः केवलं बन्धुस्नेहेन उत्पन्नः किमस्मत्कृते आत्मतत्त्वज्ञानं वर्तते स्वात्मानमपि भिन्नरीत्या जानीमः परमात्मानमपि जानीमः तथापि देहसम्बन्धेन स्वकीयगृहे किमपि जन्ममरणादिकं भवति तर्हि वयं किं व्यग्राः न भवामः दुःखिताः न भवामः हर्षविह्वलाः न भवामः एव किं तर्हि वयं न जानीमः इत्यर्थो वा जानतोपि विद्यमानेन बन्धुस्नेहेन कर्मगत्यनुगुणं शोकमोहादिकं भवत्येव तत्तु वयम् अवगच्छामः एव अतः एतस्य कृते जीवातिरिक्तः आत्मा देहातिरिक्तः जीवात्मा इत्यादि विषये भ्रमो नास्ति भ्रम एव नास्ति संशयः कुत्र संशयोपि नास्ति निश्चितबुद्धिरेव अस्ति चेदपि कर्मगत्यनुगुणं बन्धुस्नेहेन समुत्पन्नः अयं शोकविशेषः तद्दूरीकरणार्थं एतावदध्ययनादिकमपि कृत्वा एतावत् धर्माचारादिनिष्ठः सन्नपि बहूनाम् अस्त्रमन्त्रतन्त्राणां च सम्पूर्णरूपेण तपःप्रभावादिना प्राप्तः सन्नपि प्राप्यापि तत्कृते भ्रमो भवति चेत् समेषां किमुत अस्माकं तु भवत्येव भ्रमः अस्मत्कृते तु संशयादिकं तु भवत्येव अतः तं व्याजीकृत्य समेषां सर्वेषां कृते एतद्विषये निश्चयबुद्धिः अस्मत्कृते भवेत् इति धिया अर्जुनं दृष्टान्तरूपेण उपादाय अस्मत्कृते अपि एषः गीताशास्त्रम् उपदिशति अतः स्पष्टयति ततोऽयमीश्वरं तन्नित्यताञ्च सर्वेश्वरत्वादि सिद्धां सामान्यतो मन्यते लोकदृष्ट्या जन्मविनाशादिदर्शनात् ततोपि किमर्थं एषः भ्राम्यति संशयः किमर्थमागतः इति चेत् सामान्यरूपेण जानाति एनमात्मानं कुतः लोकदृष्ट्या जन्ममरणादिदर्शनं लोकदृष्ट्या तु एतस्य कृतेपि जन्म अस्ति एतस्य कृते मरणमपि अस्ति नाम शरीरसम्बन्धः एव जन्म शरीरवियोगः एव मरणम् इत्येवं रूपेण एव खलु लोकदृष्ट्या भवति परन्तु लोकदृष्ट्या विद्यमानम् एतादृशं जन्ममरणादिकं
आत्मनः कृते नास्ति। लोकदृष्ट्या विद्यमानजन्ममरणादि आधारेण भवत्कृते बन्धुस्नेहेन मोहः उत्पन्नः, शोकः समुत्पन्नः। न प्रेत्य संज्ञास्ति इत्यादि श्रुत्यर्थापातप्रतीत्या च। न प्रेत्य संज्ञास्ति बृहदारण्य उपनिषद्वाक्यम्। एषः इतः गच्छति चेत् अनन्तरम् एतस्य कृते मरणं नास्ति, शरीरवियोगेन सः मृतो न भवति। न प्रेत्य संज्ञास्ति इत्यादि श्रुत्यर्थ आपातप्रतीत्या च। जीवस्य स्वभावान् यशः जानाति, परन्तु जीवस्य स्वभावान् स्वरूपान् विशेषतः न जानाति, अतः संशयः। तत्त्वतो न जानाति, अतः संशयो भवति इति न कश्चित् दोषः। अत्र दोषो नास्ति। नाम आक्षेपस्य कृते अवकाशो नास्ति इति अभिप्रायः। यथा भवन्तः क्षेत्रज्ञ तथा भवन्तः क्षेत्रज्ञाः आत्मानोऽपि नित्याः। यथा जीवाति परमात्मनो वैलक्षण्येन जीवस्वभावाः तस्मिन् न भवन्ति। यथा जीवः परमात्मा जीवस्वभावापेक्षयापि विलक्षणः, अतः परमात्मनि जीवस्वभावाः न भवन्ति। तथैव क्षेत्रज्ञाद्विलक्षणत्वेन वक्ष्यमाणेन क्षेत्रगतमनित्यादिकं। क्षेत्रज्ञाः भवन्तः इति किमर्थं वदति? भवान् क्षेत्रं न, भवान् क्षेत्रज्ञः नाम क्षेत्रात् भिन्नः। क्षेत्रज्ञात् भिन्नत्वं कथं भवत्सु? भवत्सु ज्ञत्वं वर्तते, यच्च ज्ञत्वम् अचेतने नास्ति। अतः भवन्तः आत्मानः इत्यत्र क्षेत्रज्ञशब्दप्रयोगः कृतः। नाम कोऽर्थः? एते जीवात्मानः अपि क्षेत्रापेक्षया भिन्नाः। क्षेत्रमेव जीवः इति तु सर्वथा न भवति। एवञ्च जीवपरमात्मनोर्मध्येपि भेदोऽस्ति, जीवानां मध्येपि परस्परं भेदोऽस्ति, अचेतनजीवानां मध्येपि भेदोऽस्ति। अतः दर्शनं साक्षात्कारः तत्त्वज्ञानम् इति चेत् भेद एव, दर्शनं भेद एव नः। अभेदः दर्शनं नास्ति। अभेदः दोषायत्तः भवति। अहं जीवात्मानं शरीराद् अभिन्नं ज्ञात्वा दुःखितो भवामि, हर्षितो भवामि, परन्तु वस्तुतः अनयोः अभेदो नास्ति। अतः भेदः एव तत्त्वम्। अत एव अत्र क्षेत्रज्ञाः इत्येवं रूपेण उक्तं। वक्ष्यमाणेन क्षेत्रगतम् अनित्यत्वादिकं तन्नियन्तरि जीवे न शङ्कनीयमिति भावः। क्षेत्रज्ञविलक्षणत्वात् जीवे तु क्षेत्रज्ञापेक्षया भेदः एव भवति। जीवे तु क्षेत्रज्ञे तु परमात्मापेक्षया भेदः एव भवति। एवञ्च क्षेत्रभूतशरीरापेक्षयापि क्षेत्रज्ञे जीवे भेदः एव सिद्ध्यति इत्यभिप्रायः। अतः किमर्थमिति चेत् क्षेत्रगतमनित्यत्वं तन्नियन्तरि जीवे न भवति। यथा परमात्मगतं सर्वेश्वरत्वं परमात्मत्वं जीवे न भवति, तथा क्षेत्रगतम् अनित्यत्वादिकं जीवे न भवति। कोऽयं जीवः क्षेत्रज्ञ नियन्ता,
अचेतनानां नियन्ता शरीरस्य नियन्ता नियन्तरी जीवे न शङ्कनीयमिति भावः तदग्रे एवं भगवतः सर्वेश्वरादित्यादि भाष्यं तत्र आलोकनीयम् अग्रिमे वर्गे आलोकयामः मध्याह्नं टैम्